पते सत्त्वनां पतये नमः नमस्कारमानाय व्याधिनः व्याधिनीनां पतये नमो नमः चतुर्भाय निषङ्गिने देवानां पतये नमो निषङ्गिन इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः श्रीकाकुं सत्यो कृष्णतां पतये नमो नमो श्रीमद्भ्यो नक्तञ्चरद्भ्यः प्रकृतानां पतये नमो नमः कृष्णेशिने कुलञ्चानां पतये नमो नमः भाविभ्यश्च वो नमो नमोभ्यश्च वो नमो आयश्चभ्यश्च वो नमो नमोऽस्यभ्यो विद्यभ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रभ्यश्च वो नमो नमः तिष्ठद्भ्यो तावद्भ्यश्च वो नमो नमः सदाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः व्याधिनीभ्यो विद्यन्तीभ्यश्च वो नमो नमः गुणाभ्यश्च वो नमो नमः वृषेभ्यो वृक्षपतिभ्यश्च वो नमो नमो प्रातेभ्यो प्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो माध्याक्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च सेनानिभ्यश्च वो नमो नमः क्षत्रियसङ्गीतुभ्यश्च वो नमो नमः रथभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मालेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः ऋषिभ्यो धर्मकृभ्यश्च वो नमो नमः मृगेभ्यश्च वो नमो नमः स्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युत्तकेशाय च नमः साक्षाय च नमो केशाय च शिविवेशाय च नमो वीरष्टमाय च शुभते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वशीयसे च नमो वृद्धाय च संबन्धने च नमो अग्र्याय च प्रथमाय च नमः आशवेदाजराय च नमः शीघ्र्याय च शीघ्राय च नमः ऊर्ध्याय च वस्वन्याय च नमः सत्याय च द्वितीयाय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च प्रजाय च नमो मध्यमाय च प्रगर्भाय च नमो निरन्याय च बुद्ध्याय च नमः सोभ्याय च प्रतिसर्गाय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आसुरताय च नमः शूराय च वृन्दते च नमो वर्मिणे च वरूधिने च नमो बिल्मिने च कवचिने च नमः शुकाय च शुभसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो दृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च शुचिमते च नमः तीक्ष्णेशवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीत्याय च नमः स्तूत्याय च सरस्याय च नमो आद्याय च वैशरणाय च नमः कूप्याय च वट्याय च नमो वश्याय च वश्याय च नमो मेघ्याय च वैश्याय च नमः ईद्र्याय च तप्याय च नमो वाक्याय च रेष्म्याय च नमो वाष्टव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रेवताय च दूरेवाय च नमो हन्त्रे च हन्यते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः ताराय नमः शम्भवे च मयोधवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः कीर्त्याय च कूल्याय च नमः पार्याय च भाग्याय च नमः प्रतरणाय चोत्तरणाय च नमः आर्याय च लाभ्याय च नमः षष्ट्याय च पेन्याय च नमः सिकट्याय च प्रवाक्याय च नमः च प्रपथ्याय च नमः किरूशिलाय च क्षयणाय च नमः प्रवर्धिने च पुरस्तये च नमो गोष्ठ्याय च कृत्याय च नमः स्थल्प्याय च केक्याय च नमः कार्याय च प्रदेष्टाय च नमो तलय्याय च निवेष्ट्याय च नमः पाविंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च वलप्याय च नमः ऊर्ध्याय च सूर्ण्याय च नमः पर्ण्याय च पर्णसद्याय च नमो पगुरमाणाय च विघ्नते च नमः आक्षिलते च प्रक्षिलते च नमो भक्तिकेभ्यो देवानां हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्तकेभ्यो नमः आयुर्हतेभ्यो नमः वीरकेभ्यः व्राते अन्धतस्पते दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां मा प्रेर्मा रोमो येषां किञ्चनामवद याते रुद्रशिवातनु